शिवेति द्वौ वर्णौ पठसि हठयोगादिभिरलं किमुद्दिश्यात्मानं व्यथयसि वृथा भ्रान्तिरफला। करस्थे श्रीखण्डे मृगयसि हि मुस्तांसिकतले जडादेशः कां कां दिशति विपदं नो शिव शिव। शिवेति द्वौ वर्णौ वद यदि शिवं वाञ्छति भवान् न चेदेतन्नैव श्रुतिसमयसिद्धान्तमवदम्। विना हेतोः कार्यं न खलु पठतं तून्घटमृदः न जानीषे किं वा शिवविरहितो नाप्स्यति शिवं। शिवेति द्वौ वर्णौ परमशिवकारुण्यजलधे स्थिरीकृत्य स्वान्ते मम विमलभावं कुरु सदा। चरेयं सर्वं ते निरुपमनिरातङ्कमहसां ज्वलज्जालाजाला ज्वलितमिदमासीज्जगदिति। शिवेति द्वौ वर्णौ वद वद रसज्ञे बुधगणाः भवन्तीं तन्नाम्नीमभिदधतु चैवं यदि न चेत्। न योगं रूढिं वा भजसि खलु डित्थादितुलना भवेद्दैवी शक्तिस्त्वयि विफलिता स्याद्धिचिनुहि। शिवेति द्वौ वर्णौ जगति खलु नेत्रद्वयमिदं बहिश्चक्षुर्द्वन्द्वं न हि दिशति वस्तु व्यवहितम्। इदं बाह्याभ्यन्तस्फुटविमलविज्ञानविभवं गरीयस्त्वाच्चाराद्दिशति खलु नेत्रं समधिकम्। शिवेति द्वौ वर्णौ वदनसदने यस्य महतः तदीयं पादाब्जं रघुपतिपदाब्जं प्रहसति। सतच्छित्रं तस्मिन् परमपुरुषार्थं प्रदरजो व्रजालाने मौनेर्दिशति किल संसारपतनं। शिवेति द्वौ वर्णौ सकृथवसमुच्चारणबलात् दिशेतां साम्राज्यं पुरमथन ते मुक्तिनिलयं। न चेतस्यैवान्तः किमिव निवसेदान्तरगुहा विहारे लोलः सन्निधमुदवहन्मे दृढपदम्। शिवेति द्वौ वर्णौ क्षितिजलशिखिस्पर्शनवियत् विवस्वत्सीतांशु प्रथमपुरुषैरष्टभिरिदम्। ततं विश्वं पश्चाद्वदति इति मत्वा सुखमहो नरः प्रोज्झन् सर्वं किमति न पिबेत्तन्मधुरसं। शिवेति द्वौ वर्णौ प्रकटितनिजद्वन्द्वविधया जगन्माता पित्रोर्मिथुनमदधातां श्रुतिपथे। जनास्तस्माद्यूयं तरत चरतावश्यमवनौ पितृभ्यां नैवान्यत् परमपदसम्प्राप्तिविभवे। शिवेति द्वौ वर्णौ रसिकरसनारङ्गचतुरौ मनोधर्माधर्माभ्यसन गजकण्ठीरवशिशु। वपुः कार्याकार्या व्यसनहरिणव्याघ्रकलभौ विनोदं तन्वाते किमिह मम कालापनयने। शिवेति द्वौ वर्णौ जगति वसधातु प्रकटिता विति प्रोचुः केचिद्ध्रुवमिति तदीयास्त्वचतुराः। शिवात् सूत्रोद्धारस्तदनु खलु धात्वर्थविवृतिः कथं पौर्वापर्यं वदत विबुधा संशयमिदं। शिवेति द्वौ वर्णौ गुरुमुखत एष्यन्नहरः जपिष्यत्याशास्यं न खलु तदयं पूर्णहृदयः इति प्राचीनास्ते शिवपदमुपेत्य स्थितिमिताः किमुद्दिश्याजापि शिव एवासि भगवन्। शिवेति द्वैवर्णौ मनुरयमभिन्नस्वरहलां विभेदाश्चत्वारः फलितपुरुषार्थाश्रुतिमताः। न चैकस्मिन् मन्त्रे सकलपुरुषार्थ प्रतिगतिः किमर्थं भ्रान्त्यान्मन्यन्मनु धिषणया बिभ्रथ धुरं। शिवेति द्वौ वर्णौ मधुरिमगरिम्णा मधुरसे। पयः पूरे कुत्सां न परमपरं किं जनयतां जिहासन्नाहारे सुरपुरि सदा गाङ्गसलिलं पिबन् को वा लिप्सां भजति सरसः पल्वलजले शिवेति द्वौ वर्णौ परमपदमां पाहि पदयोः मिलित्वा धावन्ते युगमभवदष्टाक्षरमनुः सकृत्तं यः को वा पठति तदधीनो गिरिधनुः परः सर्वाद्वैत प्रथितनिजसाम्राज्यविभवैः शिवेति द्वौ वर्णौ मम वपुषि सर्वाङ्गकवचौ परं सव्यासव्य प्रसरणपटिष्ठाम्बकवरौ उभावन्तर्बाह्याखितमधन कोदण्डतिलकौ भृशंस्यातां मोक्षश्रियमवसरे दातुमुदितौ शिवपदादधिको न परो मनुः शिवपदादधिका न परागतिः शिवपदादधिकं न परं पदं शिवपदादधिकं न हि शासनं शिवस्त्राता शिवो दाता शिवो माता शिवः पिता शिव एव हि मे सर्वं शिवादन्यं न वेद्म्यहं शिवपदमणिमालां ये तु कैवल्यमूलां दधति पठनमात्राद्राक्षिवाधीनचित्ताः भवति खलु भवानी भर्गयो राजधानी प्रमथविहृतिवाटी भानुभूतेश्च पेटी शिवो लिङ्गमुमैवाङ्गमनया सहितस्तथा तयोः सम्बन्ध इत्येवं पदत्रयमुपास्महे पदत्रयमुपास्महे। इति श्रीमदादिशङ्कराचार्य विरचित शिवपदमणिमाला।